नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य नवमकथायाः विषये आलोचनां करिष्यामः। एतस्याः नवमकथायाः शीर्षकस्य नाम इत्थं भवति यथा दया तथा प्रवञ्चना इति। तर्हि आगच्छन्तु तद्विषये आलोचनां कुर्मः। एकः दस्युः आसीत्। स प्रतिदिनं यात्रिभ्यः द्रव्याणि लुण्ठन् आसीत्। द्रव्यलुण्ठनात् परं नाना कष्टम् अददात्। एकदा एकः महात्मा मार्गे अश्वमारुह्य गतवान्। दस्युः ते महात्मानम् अवरुध्य उक्तवान्, भवान् भवदीयां मे ददातु तथा मम उष्ट्रं नयतु। महात्मा तद्वचने सहमतो नाभवत्। तस्मात् दस्युः महात्मानं शर्पितवान्। यथा कथञ्चिदहं तवाश्वं नेष्यामि। एतदेवोक्त्वा दस्युः अपरस्मिन् वाटे ततः निर्गतवान्। तत्र गत्वा रोगीवेषेण अहं मरिष्यामि इति आक्रोशयामास। अत्रान्तरे महात्मा अश्वमारुह्य तत्रागतवान्। इत्थमेव कष्टं विलोक्य रोगिवेषधारिणं दस्युम् अपृच्छत्, तव का वेदना भवति इति। दस्युः उदतरयत्, मम बहु कष्टं भवति, मां त्रायस्व इति। एतद्दृष्ट्वा महात्मनः मनसि दया आगता। महात्मा रोगिवेषधारिणं दस्युम् उवाच, भवान् मम अश्वस्य उपरि उपविशतु। अहं भवन्तं नगरं नीत्वा कमप्येकं चिकित्सकं दर्शयिष्यामि इति। रोगिवेषधारी दस्युः महात्मानम् उवाद, अहं चलितुं न शक्नोमि। अत्रान्तरे महात्मा दस्युं पृष्ठस्योपरि संस्थाप्य अश्वे उपावेशयत्। यदा दस्युः अश्वासीनः अभवत् तदा पद्भ्यां महात्मानं प्रक्षिप्य अधः पातितवान्। अश्वस्य मुखरज्जुं हस्ते धृत्वा अवोचत्, किं महात्मन् दृष्टवान्? अहं तवाश्वं नीतवान् खलु? आदौ त्वम् उष्ट्रस्य परिवर्त्य इति अहं न प्रायच्छ इति। महात्मा रोगिवेषधारिणं
वञ्चकं दस्यूम् अकथयत् अवश्यमेव त्वं ममास्वं नीतवान् असि। अहमपि त्वदस्वं नेतुं नेच्छामि, परन्तु एकं विषयं मनसि स्थापय इति। दस्युः अवोचत् कः विषयः? कदापि कमपि विषयमेतं न कथयिष्यसि त्वं। यदि कथयिष्यसि चेत् रोगी भिक्षुकवेषेण ये भिक्षां याचन्ते तेषु जनानां विश्वासः नैव भविष्यति। जनाः अपि तेभ्यः भिक्षां नैव दास्यन्ति। तेषां भिक्षाद्वारं सर्वदैव पिहितं भविष्यति। यदि सज्जनः भवति तर्हि स च सज्जनः तमेव चोरयिति सन्देहं करिष्यति। एतच्छ्रुत्वा दस्युहृदये परिवर्तनमागतं। स दस्युः साधूं नमस्कृत्य तन्निकटे अतिष्ठत्। अश्वमपि साधवे समार्पयत्। मस्तकं नम्रीकृत्य अवदत्, महात्मन्, मह्यम् इतोपि कञ्चिदुपदेशं प्रयच्छतु। यतः उपदेशः सर्वकाले सर्वस्थाने दातुं शक्यः। अतः अहं न जानामि कस्योपदेशस्य प्रभावः कदा मयि प्रभावयिष्यति इति। अतः उच्यते, प्रवञ्चना नैव कार्या सदा पश्य प्रवञ्चकम्। यदि प्रवञ्च्यते कैश्चित् दूरे तिष्ठन्तु सर्वदा शिक्षा। कोऽपि कृतघ्नः मा भवेत्। अद्य एतावत् पर्यन्तं नवमकथायाः विषये वयं ज्ञातवन्तः। पुनः श्वः दशमकथायाः विषये वयं ज्ञास्यामः। तावत्कालपर्यन्तं सर्वेभ्यः धन्यवादाः। नमो नमः।